वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। इदानीं परमलघुमञ्जुषायां भवतां कृते एवार्थ निरूपणं दशलकारादेश निर्णये च लादेश निरूपणम् इति अधिकृत्य अध्यापयिष्यामि। अत्र मुख्याः अंशाः ये वर्तन्ते प्रतिपादनीयाः ते इत्थं सन्ति। आदौ एवार्थ निरूपणं, तत्र एवार्थस्य अवधारणस्य त्रैविध्यम्, एव शब्दाभावेपि क्वचित् अवधारण प्रतीतिः भवति, तत्र प्रतीतौ प्रमाणं, लकाराणां वाचकत्वम् उत तिबादीनां, ततः लादेश सामान्यर्थः कः इति एते विषयाः, एते अंशाः अत्र प्रतिपाद्यन्ते। पाठस्य अस्य शीर्षकं वर्तते एवार्थ निरूपणं दशलकारादेश निर्णये तिङर्थ निरूपणं च। अस्य पूर्वपाठेन का संगति इति चेत् पूर्वस्मिन् पाठे निपातार्थ निर्णये निपात सामान्यस्य द्योतकत्व वाचकत्व निर्णयं कृत्वा निपात विशेषस्य विचारः आरब्धः आसीत्। तत्रादौ इवार्थं निरूप्य ततः नयाख्य निपात विशेषस्य विचारः कृतः। तत्रापि नयः द्वैविध्यात् कते पाठे विशिष्य तस्य द्वितीय प्रकारस्य प्रसज्य प्रतिषेधाख्यस्य विषये विस्तरेण तार्किक मतानुवाद खंडनपूर्वकं वैयाकरण सम्मतः पक्षः सिद्धान्तत्वेन उपस्थापितः। तस्य च प्रकृते इयानेव सम्बन्धः यत् तस्मिन् पाठे प्रतिपादितस्य प्रसज्य प्रतिषेधाख्यस्य निपात विशेषत्वात् प्रकृते प्रतिपाद्यमानस्य च एवाख्यस्य निपात विशेषत्वात् पूर्वतनस्य किञ्चित् स्मरणं भवतु। उभयत्रापि द्योतकत्वम् अस्माभिः स्वीक्रियते इति। ई स्मरणञ्च कीदृशमिति चेत् नैयायिकैः महान् यत्नः निपातानां वाचकत्व साधने विहितः, परन्तु तत्र दोषाणां सत्त्वात् वैयाकरणैः स्वयुक्तिभिः भाष्यादि प्रमाण सहाय्येन च तन्मतं निराकृतम्। अपि च नयर्थ बोध विषये ते प्रत्यवतिष्ठन्त एवमेव घटो न पटः इत्यत्रापि शाब्द बोध विषये तेषां मतभेदः आसीत् इति मतभेदं ते प्राकटयन् तत्सर्वं भाष्यविरुद्धत्वात् उपेक्षमिति तत्र निरूपितमासीत्। अनया रीत्या तत्र नयाख्यनिपात विशेषस्य विचारः प्रवृत्तः। प्रकृते पाठे तु एवार्थः कः इति निरूप्यते। एवार्थस्तु अवधारणम् असंभवश्च एवेचानियोगे इति वार्तिके नियोगो नाम अवधारणं तदभाव असंभव इति कैयटेन प्रतिपादितत्वात्। ततः तच्च अवधारणं त्रिविधं भवति। तत्र उदाहरण पुरस्सरं विचारयिष्यते अग्रे। एवार्थ निरूपणञ्च अंतिमः विचारः भवति निपातार्थ प्रकरणस्य। तदुत्तरम् अस्मिन् पाठे दशलकारादेश प्रकरणान्तर्गततया संक्षेपेण लकाराणां द्योतकत्वम् उत वाचकत्वम् उत लकारादेश तिङामिति व्याख्याय के तिङर्थाः इति प्रतिपादयिष्यते। ततः लडादीनाम् अर्थनिर्णयश्च अतीव संक्षेपेण करिष्यते। एवञ्च अत्र पाठे मुख्याः प्रतिपाद्याः अंशाः वर्तन्ते। एवार्थ निरूपणं, लकाराणां द्योतकत्व वाचकत्व निर्णयः, तिङर्थ निरूपणं, लादेश सामान्य निरूपणं च। अधुना एवार्थ विषये उच्यते। तत्र एवे चानियोगे इति वार्तिकेन एव निपातस्य अनियोगार्थे पूर्वरूपं भवति इति तस्य एवस्य नाम एव शब्दस्य द्वौ अर्थौ निर्धार्येते, नियोगो अनियोगश्च। तत्र वार्तिक व्याख्यावसरे कैयटः नियोगो नाम अवधारणं तदभाव असंभवश्च इति एवं प्रत्यपादयत्। अनयोः अर्थयोः एव शब्दः द्योतकः। द्योतक इति कथनेन एतस्य वाचकत्वं निराक्रियते। एतावता निपातानां द्योतकत्वस्यैव सिद्धान्ततया प्रतिपाद्यमानत्वात् अत्रापि एव शब्दः द्योतकः भवति, अवधारणस्य तत् असंभवस्य च। अत्र द्योतकत्वादेव यत्र वाक्ये एव शब्दः नास्ति तत्रापि तदर्थ प्रतीतिः भवति। सर्वं वाक्यं सावधारणम् इति वृद्धोक्तिश्च तत्र संगच्छते।
एव शब्दाभावेपि तदर्थ प्रतीतौ पस्पशायां भाष्ये एवं प्रमाणम् उपलभ्यते। तथा हि सन्ति एकपदान्यपि अवधारणानि तद्यथा अभक्षः वायुभक्ष इति अप एव भक्षयति वायुमेव भक्षयति इति गम्यते। अत्र एकपदानीति एव शब्दरहितानि इत्यर्थः। आलंकारिकास्तु एव शब्दस्य अर्थान्तरमपि गृह्णन्ति। यथा लवणमेवासौ भुङ्क्ते इत्यादौ प्राचुर्यार्थः गम्यते लवणम् आधिक्येन स्वीकरोति इति। अन्यत्र घट एव प्रसिद्धः इत्यादौ अप्यर्थकः एव शब्दः, घटो अपि प्रसिद्धः इति तदर्थः। अन्यत्र च क्वैव भोक्ष्यसे इत्यादौ असंभवार्थकः एव शब्दः, क्वचिदपि भोक्तुम् असंभवः इत्यर्थः। एवञ्च आलंकारिक मतरीत्या एव शब्दस्य अन्येपि अर्थाः सम्भवन्ति इति सामान्यतया एवार्थः कः इति निरूपितम्। तत्र मुख्यतया अवधारणम् एवार्थः नाम अवधारणं यः अर्थः सः द्योत्यः एवार्थ्यन् इति एवेन इति। तस्य अवधारणस्य त्रैविध्यम् अधुना उच्यते। उपर्युक्तः एव शब्दद्योत्यः अवधारणमपि त्रिविधम्। प्रथमं भवति विशेष्यसङ्गत एवकारे अन्ययोगविवच्छेदरूपं, द्वितीयं विशेषणसङ्गत एवकारे अयोगविवच्छेदरूपं, तृतीयं क्रियासङ्गत एवकारे अत्यन्तायोगविवच्छेदरूपं च। तदुक्तम् अयोगमन्ययोगञ्च ह्यत्यन्तायोगमेव च व्यवच्छिनत्ति धर्मस्य एवकारस्त्रिधा मतः इति। आद्यस्य अर्थः विशेष्य संगत एवकारे नाम विशेष्येण संबद्धः यः एकारः तस्मिन् अन्ययोग व्यवच्छेदः नाम अन्यस्मिन् योगो नाम विशेषणीभूत धर्मः संबन्धः तस्य व्यवच्छेदो नाम निषेधः तद्रूपम्। द्वितीयस्य तु विशेषणेन संबद्धः यः एवकारः तस्मिन् अयोग व्यवच्छेदः अयोगो नाम विशेष्ये विशेषणस्य असंबन्धः तस्य व्यवच्छेदो नाम निषेधः तद्रूपम्। अन्त्यस्य तु क्रियया संबद्धः यः एवकारः तस्मिन् अत्यन्तायोग व्यवच्छेदः अत्यन्तः नाम सर्वदा यः अयोगः नाम असंबन्धः तस्य व्यवच्छेदः निषेधः तद्रूपमिति। तत्र प्रत्येकम् उदाहरणानि अधुना उच्यन्ते। विशेष्यवाचकपदसमभिव्याहृत एव शब्दः विशेष्यात् भिन्ने विशेषणीभूत धर्मस्य संबन्धं वारयति। यथा पार्थ एव धनुर्धर इत्यत्र पार्थात् भिन्ने पुरुषे धनुर्धरत्वस्य संबंधं वारयन् पार्थे तद्धनुर्धरत्वं नियमयति इति प्रथमस्य उदाहरणम्। अतः पार्थेतरावृत्ति यद्धनुर्धरत्वं तादृश धनुर्धरत्ववान् पार्थः इति बोधः अत्र जायते। अन्ययोग व्यवच्छेदः एव शब्दस्य अर्थः अत्र अन्यः नाम भेदाश्रयः, योगः नाम संबन्धः, व्यवच्छेदो नाम अभावः इति। द्वितीयं भवति विशेषणसंगत एवकारः। तत्र विशेषणसंगत एवकारस्य अयोगः अर्थः। विशेष्ये विशेषणस्य अयोगं नाम असंबन्धं व्यवच्छिनत्ति एवकारः। अत्र असंबन्धस्य अभावः इति कथनेन नयद्वयम् आयातम्। असंबन्धः इत्यत्र एकः नै संबन्धाभावः इत्यर्थः। अभावाख्यः अपरः नै संबन्धाभावाभावः इत्युक्ते सम्बन्धः इत्येव। एवञ्च नैद्वयेन सम्बन्धस्य दृढता सम्पाद्यते। नयद्वयं प्रकृतार्थं दृढयति इति न्यायेन। यथा शङ्खः पाण्डुर एव इत्यत्र द्वाभ्यां निषेधाभ्यां नाम अभावाभ्यां प्रकृतार्थस्य पाण्डुरत्वाद्यर्थस्य दृढता बोध्यते। अत्र एवकारः विशेष्ये शङ्खे विशेषणनिष्ठ पाण्डुरत्व धर्म संबंधाभावं व्यवच्छिद्य शङ्खस्य पाण्डुरत्वं नियमयति। तेन पाण्डुरत्व संबंधाभावाभाववान् शङ्खः इति बोधः जायते, न तु नीलः इति। क्रियासंगत एवकारः अत्यन्तायोगं व्यवच्छिनत्ति। अत्यन्तः नाम अतिशयितः अयोगः संबंधाभावः तस्य व्यवच्छेदः इत्युक्ते अभावः क्रियासंगत एवकारेण बोध्यते। यथा नीलं सरोजं भवत्येव इत्यत्र कदाचित् नीलत्वगुणवदभिन्नं यत्सरोजं तत्कर्तृका सत्ता इति बोधः जायते। सरोजे
नीलभवनाभावाभावः बोध्यते। नीलभवनाभावाभावः इत्युक्ते नीलभवनम्। अत्र नीलाभिन्न सरोजकर्तृक अतिशयित संबंधाभावाभाववती सत्ता इति बोधात् इदं ज्ञायते यद् अनेन सकले कमले नीलत्वं न नियम्यते नापि अकमले अनीलत्वम् अपितु यस्मिन् कस्मिन्नपि कमले नीलत्वं द्योत्यते तेन कमलम् अन्य श्वेतादिगुणयुतोऽपि भवति इति प्रतीतिः स्फुटा जायते। इत्येतावता अवधारणस्य त्रैविध्यं यदासीत् तत् सोदाहरणं प्रपञ्चितम्। अधुना एव शब्दाभावेपि अवधारण प्रतीतिः क्वचित् भवति। तत्र प्रमाणोपन्यासः क्रियते। उपोद्घातसमये पश्पशाभाष्यस्य तत्र सन्त्येकपदान्यपि अवधारणानि अभक्ष वायुभक्ष इत्यादि स्थले एव शब्दाभावेपि अवधारणस्य प्रतीतिः भवति इति उपन्यस्तमासीत्। अधुना तत्र इतोपि प्रमाणानि उच्यन्ते। तत्र प्रथमं प्रमाणं भाष्यस्यैव। तदुक्तं भाष्ये अभक्षो ग्राम्यकुक्कुटः इत्युक्ते गम्यते तत् आरण्यो भक्ष इति सर्वं वाक्यं सावधारणं भवति इति न्यायात्। वाक्यमेतत् पस्पशायां शब्दोपदेश प्रसंगे किं शब्दोपदेशः कर्तव्यः उत अपशब्दोपदेशः आहोस्वित उभयोपदेश इति प्रश्ने अन्यतरोपदेशेन निर्वाहः इति समर्थने उक्तमिदम्। अत्र रागतः ग्राम्यारण्य कुक्कुट सामान्ये प्राप्तस्य भक्षणस्य विशेषांशे नाम ग्राम्यारण्य कुक्कुटे निषेधश्रुत्या इतरांशे नाम आरण्य कुक्कुटे विशेषांशे तु ग्राम्य कुक्कुटे निषेधश्रुत्या इतरांशे नाम आरण्य कुक्कुटे भक्षणस्य अनुज्ञानियमः प्रतीयते। ग्राम्य एव न भक्ष्यः आरण्यस्तु कुक्कुटः भक्ष्यः इति प्रथमं प्रमाणं उपन्यस्तम्। आलङ्कारिकाः अपि परिसंख्यालङ्कार प्रकरणे प्रमाणान्तरेण प्राप्तस्यैव वस्तुनः पुनः शब्देन प्रतिपादनं प्रयोजनान्तराभावात् स्वतुल्यन्याय व्यवच्छेदं गमयति इति निरूपयन्ति परिसंख्यालङ्कार प्रकरणे। परिसंख्यायाः लक्षणं तु तत्र काव्यप्रकाशे दशमे उल्लासे इत्थं वर्तते। किंचित् दृष्टमदृष्टं वा कथितं प्रकल्पते ताद्रगण्य व्यपोहाय परिसंख्या तु सा स्मृता इति कारिकया परिसंख्यायाः लक्षणम् उक्तमस्ति। अत्र यल्लक्षणम् उक्तं काव्यप्रकाशे तद् वृत्तीकृता एवं व्याख्यातं प्रमाणान्तरेण नाम शास्त्रपुराणादिरूपं रूपमानान्तरेण अवगतमपि वस्तु शब्देन प्रतिपादितं प्रयोजनान्तराभावात् सदृशवस्त्वन्यतर व्यवच्छेदाय यत्तु पर्यवस्यति सा परिसंख्या इति गीयते। अत्र उदाहरणं तत्र प्रदर्शितं व्याख्यायां। कौटिल्यं कचनिचये करचरणाधर दलेषु रागस्ते काठिन्यं कुचयुगले तरलत्वं नयनयोर्वसति इति आर्याछन्दसि वर्तते इदम्। अत्र कौटिल्यं कचनिचये एव अत्र कुत्रापि एव शब्दस्य नाम एवकारस्य प्रयोगः नैव कृतः मूले। नाम कौटिल्यं कचनिचये करचरणाधर दलेषु रागस्ते अत्रापि एवकारः नास्ति। काठिन्यं कुचयुगले तरलत्वं नयनयोर्वसति इति चतुर्षु अपि स्थलेषु एवकारं विनापि कथं तत्र एवकार प्रतीतिः अवधारण प्रतीतिः इति अधुना विव्रियते। कौटिल्यं कचनिचये एव न तु हृदये। कचनिचये कौटिल्यं न तु हृदये। रागः करचरणाधर दलेषु एव नान्यस्मिन् जने। काठिन्यं कुचयुगले एव न तु हृदये। तरलत्वं नयनयोरेव न तु मनसि इति परिसंख्या सदृशवस्त्वन्यतर व्यवच्छेदा तत्र वर्तते इति ज्ञायते। अस्तु प्रकृतमनुसरामः। इदं तावत् प्रसंगादुक्तं तत्र लक्षण उदाहरणञ्च लक्षणोदाहरणञ्च प्रसंगादुक्तम्। एवञ्च आलङ्कारिकोक्त परिसंख्यालङ्कारे एवं विनापि अवधारण प्रतीति इति प्रतिपादितम्। अत्र प्रमाणान्तरमपि वर्तते। यथा भागवतेऽपि उक्तं लोके व्यवायमिषमद्य सेवा नित्यास्तु जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञ
सुराग्रहैरासु निवृत्तिरिष्टा इति। लोके व्यवाय मिषमद्य सेवा नित्यास्तु जन्तोर्नहि तत्र चोदना व्यवस्थितिस्तेषु विवाह यज्ञ सुराग्रहैः आसु निवृत्तिरिष्टा इति। अत्र व्यवायो नाम मैथुनम, आमिषम मत्स्यादि, मद्यम सुरापानम इत्येतेषां सेवनं जन्तोः नाम प्राणिमात्रस्य नित्या नाम रागतः प्राप्ता, अतः तत्र चोदना विधिर्नास्ति। अत्र एवं प्रश्नः वर्तते, मैथुन मांसभक्षण सुरापानादिषु मानवानां रागतः प्रवृत्ति दर्शनात् तत्र विधानस्य न कापि आवश्यकता। तथा सति ऋतौ भार्याम् उपेयात् हुतशेषं भक्षयेत् सोत्रामण्यां सुराग्रहान् गृह्णाति इत्यादि विधानस्य वैयर्थ्यं स्यादिति चेत् आक्षेपस्य अत्र समाधानम् इत्थम्। एते विधयः तत्तद् विशेषावसरेषु एव मैथुनादीनां पुनर्विधानं सूचयन्ति, पुनर्विधानस्य फलं तु एतद्व्यतिरिक्तावसरे मैथुनादीनां निवृत्तिः इति। अत्रापि एव शब्दाभावे नियमप्रतीतिः पुनर्विधानसामर्थ्यात् यथोच्यते सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति इति न्यायात्। अत्र त्रिविध नियमप्रतीतिः भवति इति बोध्यं। कथं? तथा हि ऋतावेव, ऋतौ भार्याम् उपेयादित्यत्र ऋतावेव भार्यामेव उपेयादेव इति त्रिविध नियमस्य प्रतीतिः। तत्र नारीणां रजोदर्शनादनन्तराः षोडशनिशाः ऋतुकालः इति कथ्यते। तत्र प्रथमेन ऋतुभिन्नकाले भार्यागमननिवृत्तिः फलम्, ऋतुकाले गमनं, तद्भिन्नकाले तु न इति निवृत्तिः फलम्। द्वितीयेन विवाहेतर स्त्रीगमन निवृत्तिः फलम्, यतो हि भार्या इत्युक्ते विवाहिता इत्यर्थः। तृतीयेन अनृतौ अनुपगमे ब्रह्मचर्यमुक्तम्, ऋतुकाले उपेयादेव तदतिरिक्ते काले तु अनुपगमे ब्रह्मचर्यम् इति। तेन ऋतुकाले गम्या अतएव ऋतुस्नातां तु यो भार्यां न गच्छति स मूढधीः इत्यादि रीत्या स्मृतिषु प्रायश्चित्तम् इत्यादि उक्तम्। एवञ्च नियमेन अन्यनिवृत्तिफलकत्वम् इति आयातम्। तदुक्तं मीमांसाशास्त्रेऽपि तन्त्रवार्तिके विधिरत्यन्तमप्राप्तौ नियमः पाक्षिके सति तत्र चान्यत्र च प्राप्तौ परिसंख्येति गीयते इति तन्त्रवार्तिके इयं कारिका वर्तते। अत्र अयं भावः, यस्य यदर्थत्वं प्रमाणान्तरेण अत्यन्तमप्राप्तं यो विधिः सः अपूर्वविधिः, यथा स्वर्गकामो यजेत। अत्र यागस्य हि स्वर्गार्थत्वं न प्रमाणान्तरेण प्राप्तं किन्तु अनेनैव विधिना सूच्यते इति कृत्वा भवत्ययम् अपूर्वविधिः। पक्षे प्राप्तस्य तु यो विधिः स नियमविधिः, यथा व्रीहीन् अवहन्ति इत्यत्र नखविदलनादिना अवहनेन च वैतुष्य संभवे पाक्षिकत्वेन अत्र नियमः क्रियते, अवहननेनैव वैतुष्यं कार्यम्। उभयस्य युगपत् प्राप्तौ इतर व्यावृत्तिपरो विधिः परिसंख्या विधिः, यथा पंचनखा इत्यत्र क्षुत्प्रतिघातः यद्यपि शशकादिमांसैः श्वादिमांसैश्च भवति तथापि शशकादिमांसैरेव कर्तव्य इति परिसंख्यायते पंचनखा इत्यनेन। यद्यपि परिसंख्यायां नियमे च स्वार्थहानिः इत्युक्ते श्रुतस्य स्वार्थस्य पंचनखभक्षणस्य हानिः नाम परित्यागः। प्राप्तबाधः इति द्वितीयः दोषः, प्राप्तस्य च पंचातिरिक्त पंचनखभक्षणस्य बाधः। परार्थकल्पना नाम अश्रुतकल्पना, अश्रुतपंचातिरिक्त पंचनख भक्षण निवृत्तिकल्पनम् इति दोषत्रयं वर्तते परिसंख्यायां। तथापि अनन्यगत्या स्वीक्रियते एव इति वृद्धोक्तिः। पंच एव पंचनखा भक्ष्या इति तात्पर्येण भाष्ये अस्य नियमत्वेन व्यवहारात् नियमपदेन परिसंख्यापि व्याकरणे गृह्यते इति ज्ञातव्यम्। अन्यनिवृत्ति रूपफलकस्य अत्रापि तुल्यत्वात् अनया रीत्या निपातार्थ प्रकरणे एवार्थ निर्णयः समाप्तः, समाप्तं च निपातार्थ प्रकरणम्। अधुना अग्रिम प्रकरणं भवति ग्रन्थे दशलकारादेश निर्णयः इति।
तद्विषये अधुना चर्चां कुर्मः। धात्वर्थ निरूपणानन्तरं ततो विधीयमानानां लकाराणां तदादेशानां वा को अर्थः इति विचारोऽपि आवश्यकः इत्यतः ग्रन्थकारः दशलकारादेशार्थनिर्णयाख्यं प्रकरणम् आरब्धवान्। तत्र लकाराणां वाचकत्वं नैयायिकाः अभ्युपगच्छन्ति, शाब्दिकास्तु तदादेशानां तिबादीनाम्। एवञ्च प्रकरणे अस्मिन् स्थानीनां वाचकत्वम् उत आदेशानाम् इति प्रथमतः विचार्य ततः प्रत्येकं लकार विशिष्ट तदादेशस्य अर्थनिर्णयाय यतामहे। आदौ लकाराणां वाचकत्वम् उत तिबादीनाम् इति निर्णयः अत्र प्रस्तूयते। अत्र नैयायिकाः लकारस्यैव अर्थवाचकत्वं न तु तदादेशानां, तदनुसारेण लादेशानां तिबादीनाम् अनेकत्वात् तत्र शक्तिकल्पने अनन्तवाचकता शक्तीनां कल्पनारूप गौरवम् एकम्, अपरञ्च तिबादीनां वाचकत्वे एधाञ्चक्रे इत्यादौ तेषां लुकि अभावरूपतया अभीष्टार्थप्रतीतिः न स्यात्। लकाराणां जातिरूपदाधारेण ऐक्यात् तेषां वाचकत्वे एकयैव शक्त्या निर्वाहात् सर्वत्र निर्वाह संभवेन लाघवं भवति। एतदतिरिक्तं सूत्रकारेणापि लक्कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण लकाराणामेव वाचकत्वं समर्थितं। नाम लकाराः कर्तरि कर्मणि भावे च भवन्ति इति स्पष्टमुक्तं। यतः अभीष्टार्थे कर्तरि कर्मणि भावे च अनेन लकाराणां विधानात्। एवमेव वर्तमाने लट् इत्यादि स्थलेषु ज्ञातव्यं, नाम वर्तमानार्थे लट् भवति इति तेन सूत्रेषु लकाराणाम् अर्थः निर्दिष्टा पाणिनिना, न तथा तिबादीनाम् इति लाघवात् शास्त्रसम्मतत्वाच्च लकाराणामेव वाचकत्वम् उचितं न तु तिबादी आदेशानाम् इति नैयायिकाः अभिप्रयन्ति। शाब्दिकास्तु उच्चारितस्यैव अर्थप्रत्यायकत्वं न तु अनुच्चारितस्य इति भाष्यवचनात् आख्यातप्रयोगे तिबादीनामेव उच्चारणात्। व्यवहारेऽपि अज्ञातलकाराणामपि, अज्ञातलकाराणां नाम यः लकारं न जानाति तस्यापि तिबादिभ्य एव अर्थबाधदर्शनादनुभवस्य प्रमाणान्तरश्रेष्ठ्याच्च, यतो हि अनुभव परम प्रमाण इति अनुभवस्य प्रमाणान्तरश्रेष्ठ्याच्च तिबादीनामेव वाचकत्वं न तु लकाराणाम् इति मन्यन्ते शाब्दिकाः। यदि तिबादीनामेव वाचकत्वं मन्येत तर्हि कथं भगवता पाणिनिना वर्तमाने लट् लःकर्मणि च भावे च कर्मकेभ्य इत्यादि सूत्रेषु तत्तद्विशिष्टार्थवाचकरूपेण लकाराणां विधानं कृतमिति चेत् उच्यते तिबादीनामर्थवाचकानां शास्त्रीय कार्यनिर्वाहाय स्थानित्वेन कल्पितेषु लकारेषु आरोपं कृत्वा तथा सूत्राणि प्रणीतानि सूत्रकारेण न तु लकाराणां वस्तुतः अर्थवाचकत्वम् अवधार्य इति। तेन लकाराणां न वाचकत्वं तिबादीनामेव नाम तस् आदेशानामेव इति सिद्धम्। वस्तुतस्तु लकाराणां वाचकत्वं द्योतकत्वं उभयमपि भाष्यसम्मतम्। तत्र वर्तमाने लट् इत्यस्य वर्तमान क्रियावृत्तेर्धातोः लट् स्यात् इत्यर्थः उक्तः कौमुद्यां दीक्षितेन। तेन स्पष्टं प्रतीयते यत् वर्तमानाद्यर्थाः धातावेव वर्तमानाः, लकारास्तु तत्तद्विशेषार्थद्योतकाः इति। तत्र कालस्य सर्वाधारतया कालसामान्यवृत्तिक्रियावाचकस्य धातोः वर्तमानादिकाल विशेष विशिष्टे व्यापारे लक्षण। लडादीनां तु तात्पर्यग्राहकत्वमिति। विशिष्टलक्षणायां तात्पर्यग्राहकत्वमेव प्रकृते लडादेः द्योतकत्वम् इति सूचयति। एवमेव अयं तु आसीत् द्योतकत्वपक्षः। एवमेव विधिनिमन्त्रणामन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु लिङ् इति सूत्रे तु विद्यादिषु अर्थेषु द्योत्येषु वाच्येषु वा लिङ् स्यात् इत्युक्तम्। तेन तेषां वाचकत्वमपि इष्टम् इति आयातम्। वाचकत्वं तु अन्वयव्यतिरेकाभ्यां साधयितुं शक्यं। तथा हि लिडादिलकारसत्वे तत्तदर्थप्रतीतिः इत्यन्वयः तदभावे तु न इति व्यतिरेकः। पक्षद्वयेऽपि स्थिते किमर्थं शाब्दिकानां तिबाद्यादेशवाचकत्वम् अभिमतम् इति चेत् नाम कस्मादस्मिन्नेव पक्षे आश्रयणम् इत्युक्ते वाचकतावच्छेदकं लट्त्वलिट्त्वादिकं तदपि लडाद्यादेशे तिबादौ अनुभवसिद्धमेव अनुभवबलादेव च तत्तद्
लट्वादिकं तिबाद्यादेशेषु आरोप्यते इति बोध्यम्। अनेन तिबाद्यादेशानामेव वाचकत्वं न तु लकाराणाम् इति स्पष्टं प्रतिपादितम्। इत्येतावता लकाराणाम् उत लादेशानां वाचकत्वं वा द्योतकत्वं वा इति निरूप्य लादेश सामान्यार्थः अधुना उच्यते। तत्र संख्या विशेष काल विशेष कारक विशेष भावाः लादेश मात्रस्य अर्थाः इति मूले उक्तम्। तथा हि लडादेशस्य वर्तमानकालः शबादि समभिव्याहारे कर्ता यक्चिण समभिव्याहारे भावकर्मणि उभय समभिव्याहारे एकत्वादि संख्या च अर्थः इति तदुक्तं दीक्षितेन वैयाकरणमतोन्मज्जन कारिका ग्रन्थे फल व्यापारयोस्तत्र फले तंयक्षिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इति। यं कारिका भूषणसारे कौण्डभट्टेनापि व्याख्याता परममूलं तु वैयाकरणमतोन्मज्जन कारिका ग्रन्थ एव। अत्र अयमर्थः धातूपस्थाप्ययोः फलव्यापारयोर्मध्ये फलव्यापारयोरित्यत्र निर्धारणे षष्ठी इति ज्ञातव्यं कर्मकर्त्राश्रययोर्मध्ये इत्यर्थः। एवञ्च धातूपस्थाप्ययोः फलव्यापारयोर्मध्ये तङादयः फले आश्रयान्वयं द्योतयन्ति शबादयश्च व्यापारे। फलान्वयाश्रयस्य कर्मत्वात् कर्मद्योतकाः व्यापाराश्रयस्य कर्तृत्वात् कर्तृद्योतकाः इति समुदायार्थः। अनेन कर्तृकर्म संख्याकालाः तिङर्थः इति सिद्धम्। तत्र आधाराधेय संबंधेन कर्ता व्यापारस्य विशेषणं यतः व्यापारः कर्तरि आश्रितः। फलस्य कर्माश्रितत्वात् कर्म फलस्य विशेषणं संख्या कर्तृप्रत्यये कर्तरि कर्म प्रत्यये कर्मणि विशेषणं भवति समानप्रत्ययोपात्तत्वात्। इत्थम् आख्याताद्यः शाब्दबोधो भवति सः व्यापार प्रधानः यस्य संख्या विशिष्टकारकं विशेषणं भवति। कर्तृवाच्ये तु कर्ता कर्मवाच्ये तु कर्म व्यापारस्य विशेषणे भवतः। एतदतिरिक्तं कालोऽपि व्यापारस्य विशेषणं कर्तृवाच्ये भाववाच्ये च क्रिया प्राधान्यं कर्मवाच्ये तु फलस्य प्राधान्यं। कर्तृवाच्ये फलमपि व्यापार विशेषणम् इति एतदेव दीक्षितेन स्वरचितकारिकायाम् उक्तं। फलव्यापारयोर्धातुः आश्रये तु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति। अस्याः कारिकायाः अर्थस्तु विस्तरेण धात्वर्थ प्रकरणे विचारितः। नाम फलव्यापारौ धात्वर्थः भवतः इति। तिङर्थः कर्ता व्यापारे कर्म च फले विशेषणम् इति मुख्यांशः प्रकृते अपेक्षितः। तत्र क्रियाप्रधानमाख्यातम् इति यास्कोक्तौ क्रियापदं करणव्युत्पत्त्या व्यापारपरं कर्मव्युत्पत्त्या फलपरं तेन कर्तृप्रत्ययस्थले फलविशिष्ट व्यापारविशेष्यकः कर्मप्रत्ययस्थले तु व्यापारविशिष्ट फलविशेष्यकः शाब्दबोधः इति फलति। तथा च ग्रामं गच्छति चैत्रः इत्यत्र एकत्वावच्छिन्न चैत्राभिन्न कर्तृकः वर्तमानकालिकः ग्रामाभिन्न कर्मनिष्ठः यः संयोगः तदनुकूलो व्यापारः इति अर्थः आगच्छति। कर्तृप्रत्ययस्थले ग्रामो गम्यते चैत्रेण इत्यत्र तु चैत्रकर्तृक व्यापारजन्य एकत्वावच्छिन्न ग्रामाभिन्न कर्मनिष्ठः संयोगः इति बोधः संपद्यते। इत्येतावता लादेश सामान्यार्थोऽपि निरूपितः कर्तृकर्म संख्याकाला हि तदर्थः। एतावता पाठस्तु अयं संपन्नः। अस्मिन् पाठे ये विषयाः अस्माभिः प्रतिपादिताः भवद्भिः अधीताश्च तेषाम् अधीतानां विषयाणां सिंहावलोकनन्यायेन पुनरेकवारम् उपस्थापनं क्रियते साररूपेण। तथा हि अत्र पाठे आरम्भे एव निपातस्य द्विविधः अर्थः भवति। अवधारणम् असम्भवश्चेति कैयटोक्तेः एवे चानियोगे इति वार्तिकात् तथार्थलाभात् इति कैयटेन प्रतिपादितत्वात् अयञ्च अर्थः एवेन द्योत्यः न तु वाच्यः। क्वचित् एवकारं विनापि तदर्थप्रतीतिः भवति। तत्र अभक्षः वायुभक्षः इति पश्पशा भाष्यं प्रमाणं वर्तते। आलङ्कारिकास्तु एतद्व्यतिरिक्तमपि एवार्थः वर्तते इति स्वीकुर्वन्ति। तत्र लवणमेव असौ भुङ्क्ते इत्यत्र प्राचुर्यार्थे
घट एव प्रसिद्धः इत्यत्र अप्यर्थे क्वेव भोक्ष्यसे इत्यत्र असंभवे अर्थे एवकारश्च वर्तते इति निरूपयन्ति। तच्च अवधारणं त्रिविधं भवति। विशेष्य संगतः अन्ययोग व्यवच्छेद रूपः पार्थ एव धनुर्धर इत्यादौ प्रथमः। विशेषण संगतः अयोग व्यवच्छेद रूपः शंखः पाण्डुर एव इत्यादौ द्वितीयः। क्रिया संगतः अत्यंतायोग व्यवच्छेद रूपः नीलं सरोजं भवत्येव इत्यादौ तृतीयः। ततः क्वचित् एवकारं विनापि तदर्थ प्रतीतिरित्यत्र बहूनि प्रमाणानि प्रदर्शितानि। तत्र पस्पशायां भाष्ये अभक्ष्यः ग्राम्यकुक्कुटः इत्यादौ नाम शब्दोपदेशः कर्तव्य उत अपशब्दोपदेश आहोस्वित उभयोपदेश इत्यादि शब्दोपदेश प्रकरणे अयं प्रसंगः आगतः। तत्र भाष्यकारेण अभक्ष्यः ग्राम्यकुक्कुटः इत्यादौ आरण्ये एव भक्ष्यः इति गम्यते इत्युक्तम्। अत्र यद्यपि एवकारः नास्ति तथापि तत्र ग्राम्यकुक्कुटस्य निवृत्तिफलकत्वात् एवकारः अत्र गम्यते इत्युक्तम्। आलङ्कारिकाः अपि परिसंख्यालङ्कारवर्णने एवकारं विनापि तदर्थप्रतीतौ उदाहृतवन्तः। एवमेव भागवतश्लोकोऽपि प्रमाणत्वेन उपन्यस्तः अत्रार्थे। ततः अन्ते मीमांसा शास्त्रोक्त अपूर्वविधिः नियमविधिः परिसंख्याविधिः विषये परिसंख्याविधिः इति त्रिविधतया तत्र वर्तते इति प्रस्तूय वैयाकरणैः नियम परिसंख्ययोः ऐक्यं मन्यते उभयोरपि अन्यनिवृत्तिफलकत्वात्। अनेन निपातार्थ प्रकरणस्य विषयं समाप्य अग्रे दशलकारादेशार्थ निरूपणाख्य प्रकरणस्य आरम्भः कृतः। तत्र लकाराणां वाचकत्वं नैयायिकमते शाब्दिकमते तु तदादेशानां तिबादीनां वाचकत्वम् इति युक्त्या प्रतिपादितं। नैयायिकाः स्वमते लकाराणां न्यूनत्वात् तत्र शक्तिकल्पनम् उचितं लाघवाय। आदेशानाञ्च बहुसंख्यकत्वात् तत्तदादेशे शक्तिकल्पनं गौरवाय भवति। किंच लक्कर्मणि च भावे वर्तमाने लट् इत्यादि रीत्या सूत्रप्रणयनात् सूत्रकारस्यापि लकाराणामेव वाचकत्वं सम्मतम् इति वदन्ति। शाब्दिकास्तु अनुभवबलात् आदेशेषु एव व्यवहारदर्शनात् उच्चारित एव शब्दः अर्थप्रत्यायकः नानुच्चारितः इति भाष्यवचनाच्च लादेश तिबादीनामेव तत्तत्प्रयोगे उच्चारितत्वात् तेषामेव वाचकत्वम्। यद्वा लडादयः क्रियासामान्यवाचकस्य धातोः वर्तमानाद्यर्थानां तात्पर्यग्राहकाः द्योतकाः इति सिद्धान्तयन्ति। ततः सामान्येन लादेशमात्रस्य को अर्थः इति विचारितं। तद्धि कर्तृकर्मसंख्याकालाः तत्र भूषणकारिका च स्वमतसमर्थनाय प्रस्तुता इति विचारेण इत्येतावता विचारेण अयं पाठः समाप्तः। शुभमस्तु।